दुर्गा दुर्गातिशमनी दुर्गा पद्मिनिवारिणी दुर्गमच्छेदिनी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापः दुर्गमज्ञानदा दुर्गदैत्यलोकदवानला दुर्गा दुर्गातिशमनी दुर्गा पद्मिनिवारिणी दुर्गमच्छेदिनी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापः दुर्गमज्ञानदा दुर्गदैत्यलोकदवानला। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः विनियोगः। ओम प्रथम चरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदः स्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथम चरित्र पाठे विनियोगः। ध्यानम् खड्गं चक्रगदेषु चापपरिघान् शूलम्बुशोण्डीं शिरः शङ्खं सन्दधतीं करे त्रिनयनां शर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ सपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ओम नमः चण्डिकायै। ओम ऐं मार्कण्ड्य उवाच सावर्णे सूर्यतनयो यो नो कथ्यते श्रमः निशामयतदुत्पत्तिं विस्तरात् गदितो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णस्तनयोरवेः स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भो समस्ते क्षितिमण्डले अस्य पालया सम्यक् प्रजापुत्राणि पौरसान् बभूवुः शत्रवो भूपाकुला विध्वंसिनस्तथा तस्य तैर्भवति युद्धम् अतिप्रबलदण्डिनः न्यूनैरपि शतैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपो भवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलार्हिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः व्याजेन हृतस्वाम्यः सभूपतिः एकाकी हैमारुह्य जगाम गहनं वनं तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्ण मुनिशिष्योपशोभितः हस्तौ कञ्चित् कालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वै पालितं पूर्वं मया।